अष्टलक्ष्मी सम्प्रत् प्रदस्तवः। अथ सम्प्रत् प्रदस्तवः प्रत्यूह्यध्वान्तचण्डांशुः प्रत्यहारण्यपावकः प्रत्यूहस्य शरभः पातु नः पार्वतीसुतः। चित्सभानायकं वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाम्ब कुचाश्लिष्टकलेवरं विराहृदय पद्मस्थ त्रिकोणे शिव यासः सयो नः कुरुते लास्यमष्टलक्ष्मीः प्रयच्छतु। श्रुतिस्तम्भान्तरे चक्र युग्मे गिरिजयासः सयो नः कुरुते लास्यमष्टलक्ष्मी प्रयच्छतु। शिवकामे कुचाम्बोज सव्यभागविराजितः सयो नः कुरुते लास्यष्ट अष्टलक्ष्मीः प्रयच्छतु। करस्थ डमरुद्वान परिष्कृतरवागमः सयो नः कुरुते लास्यष्टम् अष्टलक्ष्मीः प्रयच्छतु। नारद ब्रह्म गोविन्द वीणातालमृदङ्गकैः सयो नः कुरुते लास्याष्टम् अष्टलक्ष्मीः प्रयच्छतु। जैमिनि व्याघ्रपाच्येशस्तु तिस्मेरमुकाम्बुजः सयो नः कुरुते लास्यष्टम् अष्टलक्ष्मीः प्रयच्छतु। तिल्वविप्रैस्रयी मार्गपूजिताङ्घ्रिसरोरुहः सयो नः कुरुते लास्यष्टम् अष्टलक्ष्मीः प्रयच्छतु। मन्त्रनूपरपद्पद्म जनजनि तदिञ्जुकः सयो नः कुरुते लास्यष्टम् अष्टलक्ष्मीः प्रयच्छतु। सम्प्रदमिदं स्तोत्रं प्रातरुत्थाय पठेत् अचलां श्रियम् आप्नोति नटराजप्रसादतः इति अष्टलक्ष्मी सम्प्रत् प्रदस्तवः।